कामपुरुषार्थस्य केषाञ्चित् मते काम इत्यनेन कामपुरुषार्थ इत्यस्य सिद्धिर्भवति। अन्येषां मते मनसि या काचन कामना स्थिताः ताश्च पूर्यन्ते, मोक्षः अपि भवति। अत एव अत्र यत्र योषिताकर्षणादिप्रयोगः अन्यत् यत्किमपि अस्मिन् आगमिक वशीकरणम् इत्यादि वर्तते तत्सर्वं तेषां कृते एव वर्तते। ये एकान्ततः मोक्षवाः सन्ति तेषां कृते येषाम् अनुष्ठानं वर्ज्यं। ये त्रिपुरसुन्दर्याः उपासनया भोगं मोक्षं च इच्छन्ति, भुक्तिम् इच्छन्ति, मुक्तिं च इच्छन्ति, तेषां कृते परम्परया एवं भवति। तदैव कामपुरुषार्थस्य सम्पादकत्वात् अत्र भगवत्याः मादनबीजस्य कामकलायाः ध्यानं वर्तते। तो तस्य उद्धारः यः तद्दिनम् अस्माभिः कृतं, यः अस्माभिः न अधीतं, ये नित्याषोडशकारणवः यः न अधीतं, किन्तु तस्य तथैव अस्य संक्षेपेणैव अस्मिन् यत्किमपि वर्तते तत्सर्वं संक्षेपेणैव समापयिष्यामः। यतोहि एतेषां धर्मार्थकामानां पुरुषार्थाभासः इति शास्त्रेषु लिखितम्। धर्मः पुरुषार्थाभासः, कामः अपि पुरुषार्थाभासः, अर्थस्य पुरुषार्थाभासः। मुख्यः पुरुषार्थः भवति मोक्षः। यदि तस्मिन् समर्पकत्वेन एतेषां विनियोगः भवति, एतेषाम् उपादेयत्वं तावदेव प्रयोजनं। स्वतः तु एतेषु येषां न भवति किमपि फलम्। नानाशास्त्रार्थदीक्षादिवेत्ता बहुनविश्रुतः सर्ववाङ्मयवेत्ता च सर्वज्ञो देवि जायते। एतावता वाग्भवकूटस्य सारस्वतमन्त्रस्य कूटस्य उपासना फलं प्रोक्तम्। तदनन्तरम् एकः श्लोकः वर्तते भगवत्या, सरस्वत्या लक्ष्म्या विधिहरसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा। चिरञ्जीवन्नेव क्षपित पशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान्। भगवत्याः भजने निरतः, भजनं नाम शास्त्रोक्त आगमोक्त रीत्या दीक्षादि पुरस्सरं विहित मंत्रस्य अभिषेकपूर्वकं ये विनियोगादिकं कुर्वन्ति तेषां सरस्वत्याः ते यथा उपर्युक्तफलं यत् स पण्डितघटाटोपः नानाशास्त्रार्थवेत्ता तस्य वक्त्रान्तरात् गद्यपद्यमयी वाणी विलसति। और द्वितीयं भवति तेन सर्वकामनानां प्राप्तिर्भवति रतिनयन लेह्येन वपुषा। और रतेः पातिव्रत्यं शिथिलयति, सतीव कमनीय विग्रहः जायते। तद् यदि सः अप्रियदर्शनः सन् अपि भगवत्याः कृपया स कीदृशः भवति, साक्षात् मदनोपमः, साक्षात् स तु भवति साक्षात् मनमथ एवं प्रथा वर्तते। क्यों जी, ये संति किं शिवम मणि जी रामसलाई महाभागा एतामेव पुरा विद्याम एतामेव पुरा विद्या श्रीमत्त्रिपुर सुंदरीम एतामेव पुराराध्य विद्यां त्रिपुर भैरवीं त्रैलोक्य मोहनम रूपम आकर्षीत भगवान हरिः। ये अस्य केषांचित् मते मोहिनी अवतार एव भगवती ललिताम्बा वर्तते, किन्तु भगवत्याः श्रीविद्यायाः उपासनया भगवतः विष्णोः कमनीय अतीव मनोहरं रूपं जातं। तो यतो हि भगवान् श्रीहरिः त्रिपुरसुन्दर्याः उपासकः, तेनैव भगवतः त्रैलोक्यमोहनं रूपम् आकर्षीत भगवान् हरिः। भगवत्या उपासना जन्येन प्रभावेण अन्यत्रापि प्रोक्तं नरं वर्षीयांसं नयन विरसं नरमसुजनं तवापाङ्गालोके पतितमनुधावन्ति शतशः गरदवेणी बन्धा कुचकलश विसृस्तसिचया हठात् यत्काञ्चो विगलिततुकूलाः युवत। यथा भगवान् श्रीकृष्णः
कृष्णावतारे भगवान साक्षात मन्मथ मन्मदा आसीत् तो भगवता दर्शनेन सर्वापि गोपवत्वा तत्र तास्माविर्भूच्छौरिः साक्षात मन्मथ मन्मथः नहीं अस्य स्मयमानमुखाम्बुजः पीताम्बरधरः स्रग्वी पीताम्बरधरस्रग्वी तासाम आविर्भूत यतो तत् साक्षात यतो ही भगवान कः आसीत् सर्वेषां सर्वभूतान्तरात्मा प्राणभूतः आसीत् प्राणः भवति भगवान श्रीकृष्णः भवति कृकलवायु दशावताराणां दशवायुना समन्वयः क्रियते तो दशवायुषु कृकलात्मकः भगवान श्रीकृष्णः श्रीविद्याक्रमे कृकलवायुरो भवति भगवान श्रीकृष्णः तो त्वयि धृतासवः त्वां त्वां विचिन्वते विचन्वते त्वयि धृतासवः असवः त्वयि धृताः गोपीनां प्राणाः भगवती श्रीकृष्णचन्द्रे भगवती भगवतः तत्र श्रीकृष्णे प्राणाः निविष्टाः आसन् यदि यतः प्राणेषु निर्गतेषु सत्सु जनः विसंज्ञः निपतति निष्प्राणः भवति तथैव गोप्यः तासां गोपीषु यदानीं तस्मात् अन्तर्ध्यानं गतः भगवान् तदानीं ते निवृत्तनिकुञ्जे यदानीं भगवान् तत् गोपीन् विहाय गतः तत्र विप्रलम्ब प्राणप्रयाण जन्यव्यथा गोपीभिः तत्र प्राप्ताः किन्तु यदानीं भगवान् तासाम् आविर्भूतः तदानीं साक्षात् मन्मथः अर्थात् सर्वविधाः कामनानां प्राप्तिः प्राप्ताः अर्थात सर्व कृतकृत्याः प्राप्तप्राप्त्याः गोप्यः स्थिताः अतएव एतामेव तत्सर्वं केषाञ्चित् भगवतः तत्र तु लीलाशक्तिं योगमायां वीक्षरन्तुं मनश्चक्रे योगमायामुपाश्रितः भगवतः योगमाया एव भगवती महात्रिपुरसुन्दरी वर्तते तो तया महात्रिपुरसुन्दर्याः अवलंबनेन एव भगवान एवं विधा जातः तो वस्त ककार लकार ईमकार इति भगवतः श्रीकृष्णस्य बीजमन्त्रम् अपि वर्तते एको वर्तते वंशी कलम किल हरे सखि सिद्धवीर्यः वस्तु स्वभाव प्रवृत्ति करो हि मंत्रित अन्यत्र वर्तते भागवतेऽपि अस्य वर्तते आकर्ण्य वेणुव्रणितं सह कृष्ण क्वचित् एकस्मिन् स्तोत्रे वेणुगीते तत्र ककार लकार ईमकार इत्यस्य उद्धारः क्रियते मन्मथबीजस्य तो तथा कामकलारूपा मदनाङ्कुरगोचरे उदयार्यम् अबिम्बाभा समुज्ज्वलवपुः प्रिये तत्र मदाङ्कुरः मदानां यथा प्रथमशिशिक्षोन्मेषः सुशिक्षोन्मेष हेतुभूताया भगवतः इच्छाशक्तेः विलासः वर्तते स ईक्षत यद्वा सो कामयत तो सा कामकला प्रथमा कामकला परमेश्वरस्य सशिक्षोन्मेष हेतुभूताया कामकला सा कामकला संपूर्णं ब्रह्मांड जातं व्याप्नोति भूलोकं भुवर्लोकं स्वलोकं महर्लोकं जनहलोकं तवालोकं सत्यलोकं वृष्णिगर्भब्रह्माण्डम् एकं ब्रह्माण्डं द्वितीयं ब्रह्म तस्मिन् विरजा नद्याम् अनन्तकोटि अर्बुद खर्बुद ब्रह्माण्ड बुदुदायमानाः सन्ति तान् सर्वान् भगवतः कामकला व्याप्नोति सा कामकला भगवतः किं शब्दब्रह्मात्मिकायाः कस्य मुरलीरवात् विनिर्गताः उदयार्यमं बिम्बाभा समुज्ज्वलवपुः प्रिये अत्र तथा कामकलारूपा इत्यारभ्य एकैवम् उभयात्मिका इत्यन्तेन श्लोकसमुदायेन कामराजबीजसाधनप्रकारम् उपदिशति तत्र कामराजबीजः वाग्भवबीजात्मना शक्तिं चिन्तयेत् वाग्भवबीज एव तत्र सरस्वत्या लक्ष्म्या विधिहरसपत्न वाग्भवबीज एव कामकलात्मना परिणमति इति ध्यायेत् कथं प्रणयति स्फुरद्दीपशिखाकार मूलबिन्दोः कुलपर्यन्तं मूलबिन्दुः मूलाधारे कुलप यथा वाग्भवबीजस्य अत्र वाग्भवबीजस्य अपि कुण्डलिनी परत्वं
कामकला बीजस्य भी कुंडलिनी परत्वम और अस्य शक्ति बीजस्य अर्थात ये शक्ति तृतीय ताकीय तृतीय बीजस्य भी शक्ति परत्वम पृथक पृथक अपि भवति समवेतः अपि भवति व्युत्क्रमेण अपि भवति तर्हि एव प्रोक्तम् एकैकं यदि वा पृथक्त्रमगतं यद्वा स्थितं व्युत्क्रमात् यम यम कामम अपेक्षयेन विधिना एवं कामनाभेदेन यस्य कस्यापि बीजस्य प्रामुख्येन प्राधान्येन अन्येषां योजना भवति क्वचित् तु यत् श्रीधर स्वामी मते तु अस्य शृङ्गाररस प्राधान्येन अपि भवति किं रस प्राधान्येन अपि कामकलायाः ब्रह्मतत्त्वस्य निरूपणं भवति श्रीधरस्वामिना प्रतिज्ञातं सर्वादौ क्यों जी शिवमणि जी भवता श्रीधर स्वामिनां राजपंचाध्यायी भाष्यं पठितं भाष्य न पठितं स्वामिनः भाष्य सहित स्वामिना अस्मिन् रासपञ्चाध्याय्यां शृङ्गाररस प्राधान्येन मया ब्रह्मतत्त्वं निरूप्यते शृङ्गाररसस्य प्राधान्येन अपि ब्रह्मतत्त्वस्य निरूपणं भवति ब्रह्मतत्त्वस्य निरूपणं वस्तुतः तु सदैव स्वात्माभेदेनैव भवति तत्र इच्छाशक्तेरेव तत्सर्वं विलसितं वर्तते मोक्षः यदि जनाः मोक्षम् एव न इच्छेत चेत् तस्य मुमुक्षा गुरूपसदनं महावाक्यार्थचिन्तनं महावाक्यार्थाकार वृत्तेः आसादनं तत्सर्वं मोघं यास्यति सति मुमुक्षायाः एव एते सर्वेपि गुरूपसदनम् आरभ्य जीवन्मुक्तिपर्यन्तं फलितार्थाः भवन्ति मुमुक्षा कीदृशी भवति मुमुक्षा भवति इच्छात्मिका शुद्ध विद्या मनो हि द्विविधं प्रोक्तं शुद्धं च अशुद्धमेव च अशुद्धं कामसंकल्पः शुद्धं कामविवर्जितः शुद्ध संकल्पः यदानीं यस्मिन् मनसि शुद्धः अर्थात् आत्मनः नित्यशुद्ध बुद्ध मुक्त स्वरूपस्य अभिजिगिमिषा यस्मिन् वर्तते तद्भवति मनसः शुद्धवासना शुद्धवासनामारभ्य शुद्धवासनाम् अवलम्ब्य इच्छाशक्ति प्राधान्येन अपि मोक्षः सम्पादयितुं शक्यः अशुद्धस्यपि मनसः शुद्धवासनया एव कूपनिखानकन्यायेन शोधनं भवति अतएव अत्र कामकलायाः अत्यधिकं यदि इच्छा एव न स्यात् न तु शुद्धा न तु अशुद्धा तर्हि क्वापि किमपि न सिद्ध्येत् जनानां प्रवृत्तिरेव न स्यात् तो सा कामकला अर्थात कामकला इत्यस्मिन् विद्यानन्दनाथेन अर्थरत्नावलीकारेण कामकला इत्यस्मिन् मध्यमपदलोपी समासः शार्ङ्गपार्थिवादिवत् मध्यमपदलोपी समासः इति स्वीकृतम् मध्यमपदलोपी समासः किं कामकला कामकला रूपः कामकला इत्यत्र कामकलादिबीज साधनम् अत्र मध्यम कामकला रूपः कामराज कलायाः कामराज भीत सारभूतस्य कामबीजस्य कला तत्र बीज इति मध्यमपदं लुप्तम् मध्यमपदलोपी समासः तरुणारुणतरणे बिम्बप्रभा अस्य ध्यानं भवति तरुण अरुण यथा भगवत्याः भवत्येव तृणं तस्मिन् लौहित्यमित्येतस्य सर्वस्य विमर्शः इति प्रोक्तम् स्फुरद्दीपशिखाकार आदौ तरुण आभा दीपशिखाकार रूपम और तस्य स्वरूपम बिंदुधारा प्रवर्षिणी सूक्ष्म शक्ति शिखा उष्णाति मृणालनालान्तः तत्र मृणालतन्तु विशेषूर्णेव लक्ष्यते मूलम् आरभ्य अकुलसहस्रारपर्यन्तं या विसतन्तुतनीयसी भगवत्याः कुण्डलिनी रूपं स्फुरति तस्य एवं त्रिप्रकार एकस्तु आभा द्वितीयः स्वरूपं तृतीयं प्राप्ति उपलब्धि स्थानं चिन्तनीया महाकामका कामराज बीजात्मना चिन्तनीया तत्र
प्रस्फुरद्योनि एतत्तु भवति योनिवलयमदनाङ्कुरस्थाने शक्तिमहाकामकलारूपतया महाकामराजबीजात्मना चिन्तनीया तद्भवति केवलम्। ये व्यष्टिशरीरे या काम कला भवति सा एव समष्टिशरीरेऽपि काम समष्टिब्रह्माण्डव्यापिनी कामकला भवति। उभयोः यदानीं सामञ्जस्यं भवति तदानीं ये क्षुद्रेषु कामपुरुषार्थपरिमितः साधकः न भवति, किन्तु जगज्जन्मादिहेतुत्वं तस्य यदा विरूपाक्षपञ्चाशिकायां वदति कस्मै विरूपाक्षः भगवान् वदति इन्द्राय कि सृज हर तिरोभय भवज गुरुर्जगतां। तत्र जगज्जन्मादि हेतुना सतादि विशिष्टेन ईश्वरेण ऐक्यं प्राप्नोति। अर्थात् तस्य जीवभावः परिच्छिन्न प्रमात्रत्वं यत् भवन भोग शब्देन प्राणिजातं लक्ष्यते ग्रासीकृतम् ये उपयात्र अस्माभिः अर्थरत्नावली पठ्यते कोरथः चिन्तनीय स्फुरद्दीपशिखाकारा मूला इति यावत्तु रूपम् और अरुणवर्णम् इति आभा दीपशिखाकारा दीपप्रभाव चिन्तनीया मूलशक्तिः तरुणारुणबिम्बाभः चिन्तनीया इत्युक्त्वा तदनन्तरमेव दीपशिखाकारो अपि उच्यते। अतः पूर्वपरविरोधात् न निर्णय इति तत्र दीपशिखाकारा अपि तत्र विसतन्तु तनीयसी मृणाल तत्त्वाकृतै ऊर्णवत् वर्तते और रक्तवर्णा अपि वर्तते। तो इति विरोधात् पूर्वापरविरोधात् न निर्णय इति चेत् तदीय विषयभेदेन परिहर्तव्यम्। तत्र प्रसङ्गभेदेन मम मते तु एकस्मिन् स्वरूपम् एकस्मिन् वर्णं द्वितीये स्वरूपम् और तृतीये उपलब्धिस्थानम् इति प्रोक्तम्। तरुणारुणबिम्बाभः प्रभयास्त्वतिरिक्त उदाहरणम् अतिरिक्तता उदाहरणम् प्रभायाः अतिरिक्तता उदाहरणं दीपप्रभा इति दीप्तिमत्ता। अतएव अत्र विरोधः औन्वापर्यविरोधः न भवति। बिन्दुधारा प्रवर्षिणी अत्र श्वेत बिन्दुधारा इति स्वधाधारा साराः इत्यत्र हठयोगप्रदीपकाकारे और अन्यत्र बिन्दु तत्र धारा अमृतस्य धारा रक्तवर्णा भवति इति प्रोक्तम्, किन्तु अत्र श्वेतवर्णा उपरि अस्माभिरधीतं। तत्क्षणात् क्वथितसान्द्रा लाक्षाद्रवोपमा तो मन्ये एवं व्यवस्थापनीयं यदि वाग्भवकूटस्य आरोहावरोह चिन्तनीयं तदानीं सहस्रारात् अमृतस्य धारा दुग्धसदृश श्वेतवर्णा भवति। यतो हि सरस्वती सर्वशुक्ला यदानीं कामबीजस्य प्रामुख्येन कुण्डलिन्याः आरोहावरोह प्रसङ्गः अनुसन्धीयते तदानीं कुण्डलिन्याः रक्तधारा कीदृशी क्वथित सांद्र लाक्षा द्रवोपमा। लाक्षानां लाख चपड़ा इति देशभाषायां तस्य रक्तवर्णं भवति। तो सांद्र लाक्षा द्रवः यदि क्वथितं स्यात् घनीभूतं स्यात् तादृशं रक्तवर्णं अमृतस्य धारा सा धारा सहस्रारात् द्वादशान्तात् भैरवविलात् वा अधोधः तस्य आसारः सहस्रारे द्विदले अकारादिक्षकार अकारं भवति विशुद्धिचक्रे अकारः मूले भवति क्षकारः मूले भवति षकारः और आज्ञायां भवति हलक्षमण्डली। तो एवं सर्वान् मातृकाक्षरान् सिञ्चन्ति ध्यायेत। स्फुरत् लिंग बिन्दुधारा मदशक्तिनादेन रसन्तीम्। अधशक्तिः अग्निः, मध्यशक्तिः सूर्यः, ऊर्ध्वशक्तिः चन्द्रमा। रसन्तीम् एव ऊर्ध्वं यान्तीं ध्यात्वा इति भावः। तत्र समस्त भुवना भोग कबलीकृत जीविता। तो योदो हि कुण्डलिन्यां सम्पूर्णं विश्वजातं निगृहीतं वर्तते। षड्त्रिंशत्तत्त्वात्मकं विश्वं वा षड्ध्वात्मकं विश्वं वा यद्वा ये चतुर्दश भुवनात्मकं वा विश्वं तत्सर्वं कुण्डलिन्या अभ्यन्तरे भवति। इडा पिङ्गलाया अन्तर्वर्ती सुषुम्ना तस्य मध्ये वज्रिणी तस्य मध्ये चित्रिणी चित्रिण्याः अभ्यन्तरे भवति कुण्डलिनी भगवती। तस्यां कुण्डलिनी भगवत्यां सम्पूर्णं निगृहीतं वर्तते।
तत्र एकः सङ्ग्रहश्लोकः अपि वर्तते। श्यामाकारां सकलजननीं सन्ततं भावया, यत् षट्पत्रं कमलमुदितं तस्या कर्णिकाख्याः, तस्मिन् अन्ते अन्तः प्रस्थितमुदरे यत्तदोङ्कारपीठं, तस्मिन्नन्तः कुचभरनाथां कुण्डलीतः प्रवृत्तां श्यामाकारां भुवनजननीं सन्ततं भावया। भुवनजननीं, भुवनस्य जननी, तत्र भुवनस्य कारणभूता या शक्तिः सा भुवनम् अतिरिच्यते। तया भुवनजातम् अतिरिच्यते। अत एव सा भुवनं सम्पूर्णं भुवनं तस्मिन् निगृहीतं वर्तते, तस्याः गर्भे स्थिता सकलजननी। तत्र समस्तभुवन आभोग कवलीकृत जीविता, स्वशक्ति किरण पाश जाल पाशित समस्त भुवनान्तश्चारी प्राणिनिकाय जीविता। तत्र कथं तस्य उपजीव्यं किम् इच्छाशक्तेः स्वशक्ति किरण पाशजालेभ्यः, पाशजालाः तत्र शक्तेः प्रायशः इच्छाशक्तेः बन्धकत्वं भवति। तो सम्पूर्णं पाशजालेन समस्त भुवनान्तरचारी, भुवनस्य अभ्यन्तरे ये केचन दिवान्दा प्राणिना केचित् ये एतत् चण्ड्यां किं वर्तते प्रथमे चरित्रे, मनुष्या मनुजव्याघ्रः किन्तु ते न हि केवलं किं क्षुधया पीड्यमानापि पतङ्गाञ्चावचञ्चुषुः। ये प्रथमे किं वर्तते दिवाकरमहाभाग, अनया इच्छाशक्त्याः अनया भगवत्याः पाशितः सर्वो जनः स्वस्वव्यापारे प्रवर्तते इत्यस्य अभिप्रायः। मानुषा मनुजव्याघ्रः किन्तु ते न पश्येतान् प्रथमे रात्रिसूक्ते प्रथमे चरित्रे वर्तते कि मनुष्या एव न किन्तु पशु पक्षी मृगादयः अपि ये केचन भुवनान्तरचारिणः प्राणिनिकायाः ते सर्वेपि अनया भगवत्याः पाशिताः। ये पतङ्गाञ्छावचञ्जुषो ये द्विजाः पक्षिणः स्वयं क्षुधया पीड्यमानाः अपि भगवत्याः पाशबद्धाः मोहपाशबद्धाः स्वचञ्चुवाः अन्नकणान् आदाय तावकान् प्रति आगच्छन्ति, स्वयं पीड्यमानाः अपि तान् न भक्षयन्ति, किन्तु शावकानां चञ्चु मुखे न्यस्यन्ति। तत्कथं भवति, यतो हि भगवत्याः सर्वे पाशिताः। तत् पाशः नाम अत्र पाशे नास्ति किमपि, सृष्टि स्थितिकृत्य सौकर्याय भगवत्याः स्वस्व व्यापारे सर्वे नियोजिता। और यद ये भगवत्याः अनुगृह्यन्ते ते भगवत्याः पाशा प्रमुच्यन्ते। मोहिदाश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरी। मनुष्या मनुजव्याघ्रः किन्तु ते न हि केवलं, ये किं वर्तते कोता ये पाठः क्रियते उमापा व्याघ्र आविलासा सुतान्ति लोभान्तप्यपकाराय। मानुषामनुजव्याघ्र आविलासा सुतान् प्रति लोभात् प्रत्युपकाराय लन्वेतान्तिं न पश्यति। नन्वेतां किं न पश्यति। ये मनुष्याणां तु कथा दूरतः, ये बुद्धिहीना पशुपक्षी इत्यादयः सन्ति ते भी स्वयं बुभुक्षिता अपि चञ्च्वा अन्नकणान् आदाय स्वयं न भक्षन्ति। तान् अन्नकणान् ये तत्र नीडादौ शावकानां मुखे न्यस्यन्ति, स्वयं क्षुधया पीड्यमानापि न भक्षयन्ति। तत् कथं भवति? तद्भवति अनया भगवत्या स्वशक्ति किरण पाशजाल पाशित समस्त भुवनान्तरचारी प्राणिनिकाय जीविता महास्वमहिमा क्रांति ध्वस्ता अहंकृति भूमिका। तो केवलं यत्मात्रं न यत् पाशेन सर्वे पाशिता स्वस्वप्राकारे नियोज्यन्ते। तत्र केचन प्रत्यवस्थिताः नहि वयं तु भगवत्याः अर्थात् एवं किं भवति देशभाषायां विहान लागैराउर माया, भगवत्या मायाजालं छित्त्वा वयं परम्पारं यास्यामः इति यदि केषाञ्चित् अहङ्कृतिः स्यात् चेत् महास्वमहिमा क्रान्ति ध्वस्ताहङ्कृति भौमिका। ईदृशं दुर्वारपाशेन सर्वे निबद्धाः यत् अहममिकया यदि कश्चित् एनं पाशजालं छेत्तुम् इच्छेत् चेत्
स च तत्कर्तुं न शक्ष्यते। महास्वमहिम्नाहं भावलक्षण स्वात्मेश्वर विमर्श अनुसंधानमय्येन ध्वस्तमहत्वादिपरिच्छेदाभिमान हेतु कृत्रिमाहंकार भूमि तत्र यम अहंकारं भगवती छिनत्ति यस्य ध्वंसः भवति सत्पराहन्ता न भवति किन्तु परिच्छिन्न अहंकारः अर्थात अपरप्रमातृत्वं भवति अपरप्रमातृत्वं भगवत्या छिद्यते। तो तदनन्तरं परप्रमातृत्वं परप्रमातृत्वे प्रवेशाय अपरप्रमातृत्वं भगवती छिनत्ति। महास्वमहिम्नाहं भावलक्षण स्वात्मेश्वर विमर्शानुसंधानमयेन ध्वस्तमहत्वादिपरिच्छेदादिविमान महत्वादि परिच्छेदः तत्र महत्त्वं महत्तत्वम् अपि परिच्छिन्नम् अव्यक्तम् अपि परिच्छिन्नम् अव्याकृतं छिन्नं महत्त्वं छिन्नम् अहङ्कारः अपि त्रिविध अहङ्कारः अपि तस्यापि संकोचहेतुत्वात् त्रिगुणान्तरपतित्वात् एतान् छित्त्वा क्रमेण तु ततोऽनङ्गपर्यन्तं प्रोलसन्ति अपि इत्यन्तस्य महिमाक्रान्तदस्ताहङ्कृति भूमिका महास्वमहिमाक्रान्त्या सर्वात्म परमेश्वर परम सामरस्यात्मक परानंदानुभाव अनुभाव लक्षणापहारम भाव संव्याप्ति विनाशित इदं भावादि परिचिन्नाभिमान हेतु कृत्रिम अहंकार भेद भूमिका आक्रमणेन मूलाधार आरोह क्रमेण तदनन्तरं भवति मूलाधारे आरोह मूलाधारारोह मूलाधारात् आरोह पथ अनंग पर्यन्तम् अनंग अत्र पुरा एकवारं प्रसंग अनंगः परशिवः निरअवयवत्वात् अत्र अनंग नाम कश्चित् कामदेवः नास्ति किन्तु अनंगः अत्र शिवपर्यायत्वेन स्वीकृतम् अनंगः नाम निरअवयवत्वं निरअवयवः शिवः निष्कलः शिव कल अवयवार्थम् अपि कलः कलशब्दस्य प्रयोगः प्रसिद्धम् अत एव निष्कलः अनंगः परमशिवबिन्दुपर्यन्तं भवति भगवत्याः आरोह एवं अनवरतं प्रोलसन्ति अपि शरीरानङ्गपर्यन्तम् एकैकम् उभयात्मिका कुलबिन्दोर् अकुलपर्यन्तम् अकुलबिन्दोः कुलपर्यन्तम् कुलबिन्दं तत्र भगवत्याः मूलात् सहस्रारं सहस्रात् मूलम् अत्र क्रमभेदेन वाममार्गे विश्रान्तिस्थलं मूलाधारः भवति समयाचारे सहस्रारं भवति सहस्रारे आदौ भवति सहस्रारात् मूलाधारपर्यन्तम् और वाममार्गे कुलमार्गे मूलाधारम् आरभ्य सहस्रारपर्यन्तम् एनं योनिस्थानगतानङ्गशब्दवाच्य कुलपुरुषपर्यन्तम् एकवारं पुरा आगतम् आसीत् कुलयोषित कुलं त्यक्त्वा गच्छति परपुरुषं प्रति तत्र कुल परपुरुषम् अत्र भवति अकुलपुरुषः एवम् उभयात्मिका इति एवमेका कामकलात्मा मध्यबीजाधिष्ठानभूता सृष्टिसंहारात्मना गमागमम् अनुभवन्ति उभयात्मिका परमशक्ति विधिया स सद्यः संक्षोभं नयति वनिता इति अतिलघु आत्म तत्र भगवतः शङ्करभगवत्पादानां मते योषिदाकर्षण योषितवशीकरणादिकम् अतीव तुच्छं भवति सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगां रवीन्दुस्तनयुगवती या त्रिलोकी अर्थात सप्त सप्त लोकवती त्रिलोकवती या सृष्टिः वर्तते तां सृष्टिम् आसमन्तात् स्वस्वव्यापारे ग्रहनक्षत्रादीन् स्वस्वव्यापारे प्रेरयितुं तस्य सामर्थ्यं जायते तस्य यः कामकलात्मकां भगवतीं कुण्डलिनी रूपेण अभ्युपासते। रामसलाई महाभागा समीचीनं रामसलाई सन्ति क्वचित् प्रायशः ये अतीव स्थूलदृश्वानः अस्य केवलं योषिदादि वशीकारमात्रम् अस्य मध्य कामकलायाः प्रयोजनम् इति जानन्ति यथा तदृष्टिपदगानारी सुरी वा यदि वा सुरी विद्याधरी जी सम्पदा समीचीनं कर्तव्यम् आसीत् समीचीनं बहु समीचीनं सम्पदा कामकलायाः माहात्म्यं
अभी जैसे एव योषिदाकर्षण योषित वशीकरणादि योषित साधनादि क्षुल्लकेषु प्रयोगेषु एव कामकलायाः परमं प्रयोजनम् इति मात्रैक इति जानन्ति कि अतीव संकीर्ण दृष्टवानः विद्याधरी किन्नरी यक्ष नागांगना अथवा प्रचंडतर भूपाल कन्यका सिद्ध कन्यका सर्वापि वशगा भवन्ति इति तत्र ज्वलनमण्डल दुष्प्रेक्षा मदनोत्तप्तमानसा कुल्ना प्रचलिताङ्घ्या विगूढा मदविफला यतो हि ब्राह्मणेभ्यः यद्वा देवी उपासकेभ्यः आगमशास्त्रे अर्थवादः न कल्पनीयो न भवति इति न वक्तव्यं किन्तु अ, अ, यद्यपि एवं भवति तथापि अत्रैव न पर्यवसेयं साधकैः इति अस्य परमं प्रयोजनं यतो हि अशुद्धं कामसङ्कल्पं शुद्धं कामविवर्जितं कामेन कामयेत् कामी कामं कामेषु योजयेत् एवम् आगमशास्त्रे वचनं वर्तते स्वच्छन्दे न जाने अन्यत्र क्वचित् वर्तते तो यदि कामकलायाः इच्छाशक्तेः परिष्कारम् इच्छति शुद्धवासनाम् इच्छति तर्हि अपि वासनया एव शुद्धवासना भवति मम कामसङ्कल्पं मम मनः वासनारहिता स्यात् इति वासना अपि पूर्वमुपेक्षते तो अत्र कूपनिखानकन्यायेन कूपं निखनन् निखानकः मलीमसः जायते तस्मात् कूपात् निर्गतेन जलेनैव तस्य शुद्धिर्भवति एवं वासनादि विधौ यदि वासना सच्चन्दन वनितादि विषयेन्द्रियसन्निकर्षजन्येषु भोगेषु कदाचित् चित्तस्य प्रवृत्तिः स्यात् चेत् तो तत्र पारमार्थ्या वासनया शुद्धवासनया एव तस्य तस्य वासनायाः प्रशमः भवति एकादशमे स्कन्धे अस्य बहु रमणीयं वर्तते हंसगीतायां सनक सनन्दनादयः ब्रह्माणं पृच्छन्ति स्म ब्रह्मणा नाभ्यपश्यत कर्मभिः इति ब्रह्मा तत्र सृष्टिकर्मणि व्यग्रः आसीत् हिरण्यगर्भः तो सम्यक् समाधातुं न शकितं ब्रह्मणा तदनन्तरं हंसरूपेण भगवान् श्रीहरिः अवतीर्णः सनत्कादिभ्यः हंसः भगवान् पृष्टः तेन हंसेन अस्य समाधानं कृतम् निवेदितात्मसर्वस्वा जायन्ते वशगा प्रिये चलच्चलेन्दु सदृशी बालार्क किरणारुणा चिन्तिता योषिता सम्मोहयति तत्क्षणात् ये सैव सिन्दूरवर्णाभा हृदये चिन्तिता सती सम्मोहोन्मादनाकृष्टचित्ताकर्षकरी स्मृता नियोजिता अथवा मूर्धनि वर्खन्ति रक्तबिन्दवः मूर्धनि रक्तबिन्दवः वर्षन्ति धारा संप्रयोगेन करोति विवशं जगत् अस्य कामकलायाः ध्यान कामकलायाः कामकलायाः अभ्युपासकः अस्य ये रक्तबिन्दवः पुरा सांद्र लक्तग घनीभूत सांद्र लक्तग क्वाथ सांद्र सदृशं रक्तवर्णेन अमृतेन ये आत्मनः नाडीजालं यद्वा प्रपञ्चजालं अभिषिक्तम् एवं ध्यायेत अथान्यं संप्रवक्ष्यामि प्रयोगं भुवि दुर्लभं येन विज्ञातमात्रेण साधको मदनायते तो अस्य अर्धरत्नावलीकारमते ऋजुवर्ष्णीकारमते मदनादधिको मदनात् प्रकृष्टः मदनात् यं विजिगीषति ततोपि तस्य स ततोपि बलीयान् स्यात् मनमथः सर्वान् किं करोति व्यामोहयति मनमथः सर्वान् व्यामोहयति तो मनमथस्यापि मनांसि मथयति इति मनमथ स भवति मदनात् अपि प्रकृष्टः जायते तत् तन्त्रान्तरेषु यतो हि भगवान् स्वतः भगवती त्रिपुराम्बिकायाः अभ्युपासकः आसीत् अत एव स मदनात् अपि प्रकृष्टः जातः कामराजबीजसाधकदर्शने सर्वेषां पुंसां कामपारवश्यं भवति इति तात्पर्यम् क्लिन्ना विकृतेन्द्रियः एवं तस्य कामराज पारवश्यं भवति विमूढ़ा अविविक्त चित्ता मदविफला हर्षव्याकुला निवेदितात्मसर्वस्वा सम्मोहयति इति कामकला अस्य ध्यानं वर्तते तत्र जिह्वागुणीयन्यायेन अपि अस्य
फलितार्थः यतो हि सर्वजन हृदयतः कामपुरुषार्थं बहु कुरुते कामपुरुषार्थद्वारेण यथा उक्तं श्रीधरस्वामिना तत्र शृङ्गाररसस्य प्राधान्येन वयं ब्रह्मतत्त्वस्य प्रतिपादनां ब्रह्मतत्त्वं प्रतिपादयिष्यामि इति मे प्रतिज्ञा वर्तते तद्वद् इहापि जुफाकुडीयन्यायेन कामे यतो हि कामः सर्वो जनः हृदयतः कामपुरुषार्थं बहु कुरुते अतैव कामपुरुषार्थमुखेन भगवत्याः साधनादौ आत्यन्तिके पुरुषार्थे यद्वा शिवस्य प्रत्यभिज्ञाने पर्यवसेयं स्यात् शिवं स्वात्मा भेदेन प्रत्यभिजानीयात् इति कृत्वा आगमशास्त्रम् आदौ तस्य ऐहिकं कामनां प्रदर्श्य तदनन्तरं तं साधनादौ प्रेरयति अथान्यं सम्प्रवक्ष्यामि प्रयोगं विदुर्लभं येन विज्ञातमात्रेण साधको मदनायते तो दुर्लभम शक्तिपात विहीनानां येन प्रयोगेन विज्ञातमात्रेण गुरुमुखाद् अनुष्ठानं विना एतावता केवलं यथा आसीत् देवी भागवते कथा एकस्य कस्यचित् राजकस्य कथा आसीत् कसीव अतीव ग्रामीणः कश्चित् मूर्खः मन्दबुद्धिः आसीत् तो तेन कदाचित् जनाः एवं परिवादं आकर्णितं जनाः अन्योन्यं ज्ञापयन्ति स्म अमुकः क्लीबः तस्य परिवादः भवति स्म स तु बालकः सन् क्लीबः कः क्लीबः किं क्लीबः इति तत् पकारं विस्मारित तेन क्ली इति एव जप्यते देवी भागवतस्य माहात्म्यं वर्तते सपश्चात् तस्य बिन्दु अक्षर बिना कामकलायाः जपेन यथा मूर्खा मंदाः यं कमपि नूतनं शब्दम् आकर्ण्य तं मनसा बारं आम्रीडयन् भवति न वा एवं सज् विदल्लः तेनापि क्लीब क्लीब क्ली इति वदन् भगवत्याः तस्य उपरि अनुग्रहः जातः स ईदृशः तेन एकलेन सम्पूर्णं सैन्यं पराजितम् पश्चात् क्वचित् स्वयंवरः भवति स्म हस्ती मालाम् उत्थाप्य यस्य ग्रीवायां न्यस्यति यस्य ग्रीवायां निक्षेप्स्यति स एव तस्याः भर्ता भविष्यति इति तेन सहाती तत्र हस्ती तत्र गत्वा तस्य ग्रीवायां मालिकां निक्षिप्तवान् स तु विनैव प्रयत्नं राजपुत्रः राज्ञां जामाता जातः राज्ञां यः स्वयं राज्ञां तस्य भूपालस्य नृपुनः यः जामाता तस्य वैभवस्य कियत् न्यूनता अतैव स तु केवलं तद् भवति अकस्मात् जप्ते बिन्दुं विनाप्यक्षरम् बिना बिन्दु अक्षर इत्यादीनाम् अपि जपेन तस्य किमभूत् स तु राजा एव अभूत् स सेनापतिरपि तेन सम्पूर्णं राज्यं विजितम् किन्तु दुर्लभं शक्तिपात विहीनानां यदि अधिकारी स्यात् यदि सैव अधिकारी तत्र आगमादि अधीतवेदादिशास्त्रः यदि गुरुणा अनुगृहीतः एवं कुर्यात् गुरुमुखात् लब्धमात्रेण अनुष्ठानं विना एव कुर्यात् चेत् तर्हि तस्य तु फलं स्वयं किं भवति जनको जानीते जननी जननीयं जपविधौ तवापरणे करणे विशति मनोवरणे फलमिदं जनको जानीते जननी जननीयं जपविधौ यदि विधिपूर्वकं जपेत् चेत् गुरुमुखात् इति मन्त्रं प्राप्नुयात् शक्तिपादपूर्वकं दीक्षा अभिषेकादिपूर्वकं तस्य मदनायते स्वयं कामो भवति यत्र अत्र किमाश्चर्यम् द्वितीयं ध्यानं यत् उक्तं तद्भवति कामराजयन्त्रम् आह कामस्थं काममध्यस्थं कामोदरपुटीकृतं कामेन कामयेत् कामं कामेषु निक्षेपेत् अच्छा अस्मिन्नेव अन्यत्रापि कामस्थं काममध्यस्थं कामस्थं ककार लकार और ईमकार अस्य मध्य कामस्थं कामकूटस्थं कामस्थं अर्थात कामबीजस्य अभ्यन्तरे काममध्यस्थं कामस्य ककार
ककार लकार ईंकारयोर्मध्ये लकारः कामोदरपुटीकृतं कामोदरे कामनाया उभयतः कामबीजेन सम्पुटीकृतं तेन कामेन कामयेत् कामं कामं कामेषु निक्षिपेत। ये अपरम अस्य एकस्तु अकस्मात् यथा कथंचित् कामबीजं कस्मिंश्चित् प्रसंगे आकर्ण्य तस्य अनुष्ठानजन्यं फलं भवति तत् रोचनार्था फलश्रुतिः तत्र भवति किन्तु विधिपूर्वकं यत् भवति कामराजबीज साधन प्रकारं बहुविधम् उद्दिश्य इदानीं प्राकृतबुद्धिभिः अपि अप्राप्य महाकामराजबीजेन प्रयोगान्तरम् उपदिशति शिवः। बुद्धिभिरप्राप्य तावता प्राकृतबुद्धिमताम् अपि यदि कामराजबीजं प्राप्तं तत्र कृष्णादि उपास्तौ कामराजबीजस्य भवति विनियोगः। तत्र केषाञ्चित् मते श्रीमद्भागवतस्य अपि प्रतिपाद्यः भगवान् श्रीकृष्णः तस्य च बीजमन्त्रं ये कामराजबीजं वर्तते। रक्तामृत तद्भवति यदि अष्टादशाक्षरमन्त्रस्य अष्टादशाक्षरमन्त्रः किं कृष्णाय वासुदेवाय न अष्टादशाक्षरः भवति गोपीजनवल्लभमन्त्रः कृष्णाय वासुदेवाय गोपीजनवल्लभाय स्वाहा। यदि अस्य विनियोगः भगवतः श्रीकृष्णस्य अस्य प्रतिपाद्यत्वेन भवति तर्हि श्रीमद्भागवतस्य अपि बीजमन्त्रं कामराजबीजम् एव मन्यते। काममनमदकन्दर्पमकरध्वजमोहनाख्या पञ्चबाणाः भवन्ति द्रावण मोहन शोषण रोषण हर्षण इत्यादि काममन्मथकन्दर्पमकरध्वजमोहनाख्याः पञ्चबाणाः पञ्चकामा मायाबीजबाण तृतीयबाण वाग्भवबाण तुरीयस्त्रीहृदयाख्य पञ्चबीजसमुद्भवा। तो येषां बीजमन्त्राः सन्ति ह्रीं श्रीं क्रीं ब्लूं ऐं। तो प्रायशः ये गुरुमुखादेव आगन्तव्यं तत्र दीक्षादिपूर्वकम् और यस्य यादृशी ये प्रायशः ये मातंग भगवत्याः सचिवेशानि सचिवस्थानीया एका भगवती वर्तते मातंगी राजमातंगीश्वरी तस्याः उपास्तौ अस्य रतिः प्रीतिः मनोभवा मनमथ काम मनमथ कंदर्प मकर ध्वज मोहन इत्यादीनां पूजनम् अर्चनं भवति। तो ये तस्मिन् मन्त्रे दीक्षिताः तेभ्यः एव एतेषाम् अनुष्ठानादिकं करणीयं। ह्रीं क्लीं ऐं ग्लूं स्त्रीं तेभ्यः सम्पूर्ण एतान् पञ्च कामबीजान् सम्पूर्णं श्रीचक्रं व्यावर्तते इति महात्रिपुरतापिनी उत्तर त्रिपुरतापिनी उपनिषद। कामस्थं काममध्यस्थं कामराजयन्त्रं आह कामस्थं अनेन ये संकीटं कूटाक्षरैः कामराज मंत्रस्य लेखनं कथं क्रियते इत्यस्य प्रसंगः अत्र वर्तते। बीजपञ्चकं यावत् ह्रीं सिद्धिजातम् और कामेन कामिदं कृत्वा कामस्थं क्षोभयेत् ध्रुवम्। कामेन कामयेत् कामं कामं कामेषु निक्षिपेत कामेन कामयेत् कामेन कामितं कृत्वा कामस्थं क्षोभयेत् ध्रुवम् इति कैश्चित् मते अत्र योषिदादिषु व्यवहरन् गृहस्थादिधर्म पालनावसरे अस्य विनियोगः क्रियते अस्य ध्यानादिकं क्रियते किन्तु अत्र केवलं निगदेन अत्र केवलम् उल्लेखमात्रम् अस्ति किं निक्षिपे तत्र ये विधिः लिङ्गर्थे लडर्थे लिङ्ग् वर्तते कामेषु निक्षिप्यते एवं लट् लकारः वर्तते निक्षिपेत् इति उपायोऽयम् अवताराय मूर्खस्तं मन्यते विधिम् इति कृत्वा यत्र विधानं नास्ति एवं कुर्यादिति विधानं नास्ति। अत्र बीजपञ्चकं वेष्टनं साध्यं कोणषटकं चक्रं च कामशब्देन उच्यते। कामशब्दं किं ये ह्रीं क्लीं ऐं ब्रूं स्त्रीं एतान् आहत्य काम इति नाम भवति। कामस्थं कामरूपेण ह्रीङ्कारात्मना स्थितं यद् बीजं तत् ह्रीं और क्लीं ऐं इत्यनयोर्मध्ये क्लीं बीजं भवति। तो अस्यैव उद्धारः अस्मात्
श्लोकात् भवति। कामं प्राणं प्रकुर्वीत मन्मथं कारयेद्धं प्राणं हृल्लेखा भवति प्राणं। कंदर्पं मंदिरं कृत्वा ददा भूतं च पार्वती मकरध्वजं नसेत् देवी षट्स्थानेशस्य सुकृति। मकरध्वजं कामराज कंदर्प और मकरध्वज इति पंचविधा कामाः कामस्य पंचपर्यायाः सन्ति पंचरूपाः एतान् न्यसेत्। कामेन कामितं कृत्वा काममध्यस्थं कामस्य क्लीङ्कारमध्ये स्थितं कामोदरपुटीकृतम् एतद् बीजद्वयं कामस्य अहङ्कारात्मना। अहङ्कार इत्यस्यपि कामः एव भवति। अहङ्कार तत्र अहङ्कारः ह्रीङ्कारः और एतेषामपि काम एव संज्ञा क्रियते आगमशास्त्रे। कामस्य अहङ्कारात्मनः षट्कोणरूपस्य उदरेण पुटीकृत्य षट्कोणं लिखित्वा तत्र पञ्चकामाः पञ्चबाणाः ह्रीं क्लीं ऐं ग्लूं स्त्रीं इति पञ्चबाणानां पंच अस्त्राणां पंच अस्त्राणि सन्ति। द्रावण मोहन रोषण शोषण हर्षण इत्यादि बाणानां और अत्र द्वितीयान्तः कामशब्दः कर्मव्युत्पत्त्या साध्यम् अभिदधति तद् साध्यं कामेन अन्तःस्थितेन ह्रीङ्कारेण कामयेद्। यदि शुद्धहृदयेन केवलं भगवतः श्रीकृष्णस्य यद्वा कामकलात्मिकाया भगवत्याः आराधना क्रियते तर्हि नास्ति तस्य बहु दीक्षादि विधानस्य अपेक्षा। किन्तु यदि शक्तिपातदीक्षायाः अनन्तरं शक्तिपादानन्तरं भगवतः विधिपूर्वकं यन्त्रादिकं निर्माय अस्य साधनं क्रियते तर्हि तु विधिपूर्वकम् एव सर्वं सम्पादनीयम्। तो अत्र तस्य विधिः अत्र अस्य विधिः ऋजुमशीकारः लिखति। कामस्थं ह्रीङ्कार कामेन वेष्टयेत्। कामं कामेषु निक्षेपेत् कामं ब्लूङ्काराख्यं बीजं। सर्वेपि ह्रीङ्कारः श्रीङ्कारः क्लीङ्कारः ब्लूङ्कारः स्त्रीङ्कारः सर्वेपि कामयुगपदे निर्दिश्यन्ते। षट्कोणं कृत्वा तत्र कामेन स्त्रीङ्काराख्येन बीजेन वेष्टितं कृत्वा कामस्थम् एतत् चक्रमध्ये स्थितं ध्यायन् क्षोभयेत यन्त्रम् इति शेषः। तत्र क्षोभणं यन्त्रस्य प्राणप्रतिष्ठादिभिः प्रतिष्ठापनं विधाय क्षोभणं कुर्यात् इति क्षोभयेत् इत्यस्य तात्पर्यम्। पदव्याख्यायां स्फुटं व्याख्यातं विन्यासक्रमः प्रथमं क्रोडीकृतसाध्यं भुवनेश्वरी बीजं विन्यस्य। भुवनेश्वरी बीजं हृल्लेखां विन्यस्य तस्य मध्ये साध्यन् अविधानं पुनः प्रसिद्धकां बीजम् अर्थात् क्लीङ्कारं लिखित्वा तन् षट्कोणं निर्माय तत्कोणेषु ब्लूं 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 तदनन्तरं श्रीं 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 इति परितः लिखित्वा यन्त्रं निर्माय तस्य यन्त्रस्य प्राणप्रतिष्ठादिकं विधाय इत्येव तस्य वेष्टयेद् इति इदम् अति उपहुवरम्। उपहुवरम् इत्यस्य कोऽभिप्रायः रामसराई? उपहुवरं गोपनीयं वा? गुह्यं वेदे तु उपहुवरं गुहा इत्यस्य पर्यायत्वेन आगच्छति। जी संपदा उपहुवरं गोपनीयं गुह्यं वा? जी गुह्यं भवति। एकः संहितायां मन्त्रः वर्तते। उपहुवरे गिरीणां नदीनागुं च सत्त्वमे धिया विप्रो अजायत। गुहा प्रायत्वेन लिखितम्। अत्र गुहा एव सत्यं। गुहा इत्यस्य क्षय कस्मिंश्चित् अर्थे ण्यत् वा क्षय वा इति गुह्यं भवति। गोपनीय जी संपदा वेष्टयेद् इदम् अति उपहुवरम् अति गोपनीयम्। अस्य उपपरता प्रतिपादनपरः कामपरम्परा शब्दः। जी उपहुवरत्वं नाम गोपनीयत्वम्। अन्यत् किमपि वा? अर्थरत्नावलीकारमते उपहुवरस्य किं लिखितम्? मम ध्वनिराय संपदा अहमां सम्यक् आयाति।
हाँ हाँ उपहुवरः इति पदं कश्चित् स्पष्टं तु वर्तते। उपहुवरं नाम गुहा गुह्यम् बहुवदम इति गुफा कुंडलिनी है उसमें पता। इति अत्र लिखितम्। एतत् अन्य स बहु अन्यत्र भवतां व्याख्यानेन श्रुतमासीत् गहुरम् इति गुह्यमस्मान् कुण्डलिनी इति। वेष्ठयेद् इति इदम् अति उपहुवरम् उपपूर्वक उपहुवरम् अस्य उपोहुवरदा ओ अर्धहकारः हकार अग्रे वकारः अर्धवकारः रकारश्च अस्य उपहुवरदा प्रतिपादनपरः कामपरम्परा शब्दः उपवरम् इति मम मते कि वेदे निघण्टुतिस् उपहुवरे गिरीणाम् उपहुवरः गुहा भवति। तेनैव अनुरोधेन गुह्यम् इति अत्र समीचीनं प्रतीयते। ठीक है। तदुपलक्षिततया गुह्यमस्तान् गुह्यं स कामेन कामित्वा कामस्थं क्षोभयत् ध्रुवम् अस्य अतीव गोपनीयत्वात्। तद् तद् स्वामी तत्र कामो योनि गुहा इति गुहा हसा मातरिश्वाभ्रमिन्द्रः तत्र गुहा इति कामो योनि कमला वज्रपाणि गुहा हसा गुहा ह्रीङ्कार इत्यस्य पर्यायः गुहा भवति। यतोहि अस्मिन् कामो योनि कमला वज्रपाणि गुहा इति तु ह्रीङ्कार एव। बीजनिघण्टु इत्यस्मिन् ह्रीङ्कार इत्यस्य गुहा इति नाम। उपाहवर हसा इति प्राणस्वम्पदः दातसकारेण बहिः एवं हसा तत्र अतीव गोपनीयत्वात् कूटाक्षरे तत्र कूटाक्षरेण तत्र निगुम्भितं भगवता परमेश्वरेण कामस्थं काममध्यस्थं कामोदरपुटीकृतम् इत्यस्य अर्थरत्नावलीकारस्य मते कामेन कामितं कृत्वा कामस्थं क्षोभयेत् जगत् इति अत्र पाठभेदः स्वीकृतः। पाठभेदः अन्यत्रपि कस्मिंश्चित् तन्त्रान्तरे आगच्छति। इत्यस्य अयमर्थः कामस्थं ह्रीङ्कारं तत् काममध्यस्थं मन्मथकामोदरे कुर्यात्। कामोदरपुटीकृतम् उभयकाममन्मथाख्यम् अत्र ह्रीङ्कारम् अपि कामेश्वरं श्रीङ्कारपि कामः और ऐङ्कारः अपि कामः स्त्रीङ्कारः ब्लूङ्कारः अपि कामः स्त्रीङ्कारः अपि स्त्रीमपि कामयो। तो सर्वेषां यदि काम इति संज्ञा भवति तर्हि अत्र तत्र कूटाक्षरैः ये गोपितौ सर्वेषाम् अतीव अस्य गोपनीयत्वात् मन्त्रस्य सर्वेषां कृते स्वरवः सार्वजनीना विज्ञप्तिः अस्य मन्त्रस्य मा भूत् इति कृत्वा परमेश्वरेण अर्थवादि ग्रन्थ अत्र प्रणीता भगवान् शिवः इदं कूटाक्षरैः तत्र उपहुवरः आसीत्। उपहुवरत्वम् अर्थरत्नावलीकारमते अर्थरत्नाकरणे अस्य ऋजुवर्षिणीकारमते उपहुवरत्वम् इति उपपूर्वकम् उपहुवः वेष्ठयेद् इति इदम् अति उपहुवरम् अर्थात् गोपनीय। अस्य उपहुवरता प्रतिपादनपरः कामपरम्परा शब्दः यदा कामः प्रायशः गोपनीयं भवति गोपायेत् मातृजारवत् स्वयोनिरिव पार्वती एवं तन्त्रागमेषु बहुविधः अर्थः अस्य विद्यते। अत एव उपहुवर इत्यस्य कामपरम्परा एव अस्य पृथक् एव भवति। तत्र ककारप्राधान्यात् कारिपञ्चदशी इत्यस्य कामराज अस्यापि मन्मथ एव ऋषि कामराजपरम्परायाः ऋषिः मन्मथ एव भवति। अस्य प्रयोगं भवति अथवा तृतीयं कामं राजत्वाद् वा मन्मथाक्षकामस्थाने तपुर्वास्य मोदक्या
अध्यगतमहाकामराजं निक्षिपेत किमेवम् इति कामराजसाधनप्रकरणत्वात् निश्चीयत इति कामेन कामितं कृत्वा कामेन मोहनाख्येन स्त्रीहृदयेन कामितं अत्र स्त्रीहृदयं स्त्रीबीजं तेन कामितं कुर्यात् कुवरतः मोहनाक्ष कामोदरे एतत् सर्वं यत् अस्य बहु माहात्म्यं वर्तते पञ्चबाणाः सर्वं श्रीचक्रं व्याप्नुवन् अर्थात् ये श्रीचक्रस्य समर्जने या इच्छा भवति प्रतिपादे तत् सर्वान्ते यद् प्रति अर्चनादौ प्रति आवरणस्य अर्चनादौ या इच्छा भवति सापि इच्छा भगवत्याः स्वरूपम् एवं पर्यस्तकामपञ्चकस्य मध्यस्थं साध्य जगद्चित्तयेत तत्र काचित् हेलादीनां मध्यप्रसङ्गः साध्यरूपं विश्वं तत् चिन्तयेत् अदूरविस्थितः साधकः कामबीजं साधयेदित्यभिप्रायः ये दण्डी स्वामिनः आसन् ऋषिकेशे कचित् तेषां हृदयकीर्तिः नामधेयः अन्यत्वा कश्चित् विधानम् आसीदानीं सम्यक् तेषां योगपट्टः न स्मर्यते तेभ्यः पञ्चकोटिपरिमितं कामकलायाः जपः कृतम् इति करणपरम्परया मया कृतम् किन्तु यदि अनया अत्र यत्र अनया विधिना यदि कृतं स्यात् चेत् तस्य तु जगतीं भ्रामयितुं सामर्थ्यं तावत् अभविष्यत् तस्य स्वामिनः बाह्ये भूर्जपत्रे रोचना कुङ्कुम कस्तूरी चन्दना देवी द्रव्येर रक्षां लिखित्वा यन्त्रं सात्यप्राणप्रतिष्ठापनं विधाय एवं वच्यगदां कृत्वा एवं तत् अमुकस्य रक्षां तु तत्र कां पञ्चबाणपथये बाणानाम् अस्य स्थानम् अपि दशारे भवति अन्तर्दशारे तेषां पञ्चबाणानां स्थानं भवति पञ्चबाणानां स्थाने रक्षोघ्नम् अपि भवति कामबीजं रक्षोघ्नम् अपि भवति कर्मपरम्परया ये तान्त्रिकाणां परम्परायाम् एवं मन्यते सर्वरक्षाग्रे चक्रे यावत् कामस्य वेगः शरीरे वर्तते तावत् सर्वविधा रक्षा भवति मूलाधारस्थाने दडकोटिप्रवाभासुरमहाचक्रत्रिकोणमध्ये स्फुरतकल्पानल प्रभां तेनां रक्षां चिन्तयित्वा ऊर्ध्वे स्थितसहस्रारकमलान्तरस्थ रक्तसुधा परापूरित श्रुतसुधा पुरापूरित अन्यवर्ण महाचक्रमध्यस्थत्रिकोण रक्तामृतधारासारवर्षिणीम् एतां रक्षां एतां रक्षां चिन्तयित्वा तेन अमृतापूरेण मूलाधारस्थ महाचक्रान्तर उल्लस महाचक्र मूलाधारे अस्य अधस्तात् कश्यप अप्लसहस्रारे तत्र भवति महाचक्रे अत्तकसित पंच पामवः वह्नितप्त गायत्री श्री संपूर्णं शरीरं पंचकाम श्रीकेभ्यः काम बीजेन पंचकाम बीजेभ्यः निर्गता इम अग्निं शरीरं संपूर्णं क्रान्तयष्टिं प्रापयति इति चिन्तयेत् यद्वा सात्यं पररक्षा न प्रसंग अन्यम् अभिषिञ्चेत् इति भावः अथवा कामस्थं काममध्यम इत्यादिर अर्थान्तरं लिख्यते कामस्थ काममध्यस्थं कामस्थस्य अर्थान्तरो अर्थरत्नावतारेण अतिक्रियते तेनमपि स्वाध्यस्यामः अस्य अग्रे शक्तिबीजस्वरूपात् सृष्ट्वा संहरति यदा सृष्टिसंहारपर्यन्तं शरीरे परि ये तार्तीय बीजं स्वशरीरे नयेत् अस्य शरीरात् बहिः यत् क्रियते तत् परशुरामकल्मसूत्ररीत्या परायन्त्रं निर्माय परायन्त्रं भवति पञ्चत्रिकोण परायन्त्रं तस्मिन् आवाह्य भगवतीं षोडशोपचारादिभिः सम्पूज्य अर्घ्यादिस्थापनपूर्वकं प्रकाशं तर्पयामि परशं तर्पयामि प्रकाशवर्षं तर्पयामि महाप्रकाश विमर्शात्मकां महापराम्बिकां तर्पयामि
एवं दशवारं संतृप्य तत्र ज्वालां विभाव्य और तत्र षट्त्रिंशत् तत्त्वानाम् आहुति दत्वा तदनन्तरम् अस्य जप इत्यादिकं क्रियते, किन्तु पुनः स्वशरीरे संस्थाप्यते। शक्तिबीजं शक्तिबीजस्वरूपात् सृष्ट्वा संहरति यदा सृष्टिसंहारपर्यन्तं शरीरे परिचिन्तये तादौ सृष्टिक्रमः अत्यन्तं पर्यन्तं शक्तिबीजस्य स्वशरीरे एव उपासना भवति। अस्य विस्तरः श्वः तीक्ष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दकरत्वात्म परमार्थाव किञ्चित् अनुकूलं वर्तते उषदादिशेरते तेन किमपि शैथिल्यं जायते इति अहं शिशिरे सुखं तिष्ठामि न ग्रीष्म उष्णता में न रोचते। कुप्यन्ति कृपया पवनतनया इति। अच्छा जी, नारायण।